हिरण्मयीं लक्ष्मी जातवेदो ममावह ॐ कामावजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् ॐ अश्वपूर्णां रथमध्यामस्ति नारप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी द्विषताम् ॐ कांसोऽस्तिकामिरण्यप्राकारामाद्रां जलन्तीं तृप्तां दर्पयन्तीं मध्ये स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् ॐ चन्द्राम्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां त्वां पद्मनेमिं शरणमहं प्रपद्ये अलक्ष्मीर्मेण शतां त्वां वृणोमि ॐ आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाशभाया लक्ष्मी ॐ उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽसि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे ॐ श्रुत्पिपासामला ज्येष्ठा लक्ष्मीनाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुत मे गृहात् ॐ गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्गरीषिणीमीश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् ॐ मनसा काममाकूतिं वाच सत्यमशीमहि पशूनां रूपमन्नस्यामयि श्रीः श्रेतां यशः ॐ कर्दमेन प्रजा भूता मयि सम्भ्रमकर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् ॐ आपासृजन्तु सिद्धानि चिक्लितवथ मे गृहे च देवी मातरं श्रियं वासय मे कुले ॐ आद्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ॐ आद्रां यकर्णीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह